प्रभाववत्तदिगि वन्दे तत्रंगनाथस्य मान्यं पादुकयोर्युगम् उन्नतानाम् अवनतिः नतानाम् यत्र चोन्नतिः वन्दे तत्रंगनाथस्य मान्यं पादुकयोर्युगम् उन्नतानाम् अवनतिः नतानाम् यत्र चोन्नतिः निस्तेषम् अम्बरतलम् यधिपत्तिका स्यात् सप्तान्नवि यदि समेत्यमशी भवित्री वक्ता सहस्रवदन पुरुष स्वयं चेत् लिख्येत रंगपति पादुकयो प्रभावः वेदोपब्रह्मण कुतूहलिना निबद्धं विश्वंभरा श्रुतिभवेन महर्षिणायते व्यासेन यश्च मधुसूदन पादरक्षे देशक्षुचि त्वतनुभावम् अवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्ध धियो यतावत् रामायणे रघुपुरंदर पादरक्षे शश्वत्प्रपञ्जितमिदं परयैव वृत्त्या संक्षेप विस्तर दशासु तवानुभावम् अल्पश्रुतैरभिजनैरनुमीयसे त्वं रङ्गेश पादुनियतं निगमोपगीता सारं तदर्थम् उपब्रह्मयितुं प्रणीतं रामायणं तव महिम्नि यत प्रमाणम् तिष्ठन्तु शितयस्ततोऽपि महितं जागर्ति तत्पादुके तत्तादृक् प्रथनाय तावक गुण ग्रामाय रामायणम् यस्यासीदरविन्द सम्भववधू मञ्जीरसिञ्जारव स्पर्धादुर्धरपादबद्धपणिति वल्मीकजन्मा कविः भक्तिप्रक्वपुरप्रभञ्जनजटा वाटीशनीढःपुर चूडारग्वदवासना परिमल ध्याने तुमपादुके रंगक्षोणि मृदंग्रि पद्मयुगली पूर्ण प्रपत्ते फलम निश्चिन्वन्ति विपश्चित शमधना नित्यं यदुत्तम सनम माधर्मादव पादुके तव गुणान् कस्तोदुम् अस्तो खदी कोटीरेषु यदर्पण प्रणयिनां सेवाक्षणे स्वर्गिणां अन्योन्यं क्षिपतामहं प्रतमिका सम्मर्दकोलाहलं विक्ष्वक्षेन विहार वेत्रलतिका कम्पश्चिराल्लुम्फति योषिद्भूतदिशन् अफोडशकट स्तेमानि वैमानिक स्रोतस्मिन् उपलम्भनानि वसिदो दञ्जत्परीक्षिन्ति च दूत्यादिष्वपि दुर्वचानि पदयो कृत्यानि मत्वेव यते दत्ते तत्प्रणयम् तदेव चरणत्राणं वृणे रङ्गिणः वन्दे तन्मधुकैटभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिभरा न तेन शिरसा यत्र क्वचिद्बिभ्रति विद्रब्रह्मविनाडिकावधिपद व्यत्यास शंखाभर
त्रासोत्कम्पदश विषन्तुलधृति त्रैविष्टपानां गणः पद्माकांत पदान्तरङ्गविभवोद्रिक्तं पदत्रम्बजे यद्भक्त्या नमतां त्रिविष्टपसदां चूडापदेष्वर्पितम् नित्यापीतनकेन्दु दीदिदिसुधा सन्दोहमुच्चैर्वमत् अन्तर्नून ममान्तमन्तिकलसत् शेषापटश्चत्मना तद्विष्णो परमं पदत्रयुगणं त्रय्यन्तपर्यन्तकं चिन्तातीतविभूतिकं वितरतु श्रेयांसि भूयांसि नः यद्विक्रान्तिदशा समुत्थितपद पश्यन्ति पातस्विनी सख्येनेव सदा नतस्य तनुते मौलौ स्थितिं शूलिनः अम्बुन्यम्बुनिदेरनन्यगतिभिर्मीनैः कियत् गम्यते क्लेशेनाभि कियत् व्यलङ्गिरभसोत् तुङ्गैः प्लवङ्गेश्वरैः विज्ञाता कियति पुनः चितिभृता मन्तेन गम्भीरता किं तै केशवपादुका गुणमहाम्भोधे तटत्ता वयम् पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अविदितपरिपाकं चन्द्रमुत्तं संयन्ते परिणतभुवनं तत् पद्ममध्यासते वा सकृतपि किल मूर्ध्ना शार्ङ्गिणः पादुके त्वां मनुजम् अनुवहन्तं देहबन्धव्यपाये उपचरति यथार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यो जोषमात्ते कृतान्तः पदसरसिजमेतत्पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भुम्ना दधितमपरता चेत् तिष्ठतस्तस्य नित्यम् कथमिव विदितार्ता त्वां भजन्ते महान्तः क्षितिशिरसि निगूढं कर्मणां चोदितानां त्वदवधि विनिवेशं नाधिगन्तुं क्षमाणां परिहसति मुरारे पादुके बालिशानां पशुवद परिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमज्ञं दैत्यजित्पादरक्षे नमति महति देवे नाकसिन्दोर्विशीर्णाः मुहुरहिपदि चूडा मौलिरत्नाभिगादात् परिणत लघिमान पादसामूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौलिदेशे श्रुतीनां वससि च सुखवीणां वर्तसे नित्यमेका तदितमवगतं ते शाश्वतं वैश्वरूप्यम् परिसरविनथानां मूर्धिदुर्वर्णपङ्क्तिं परिणमयसि सौरे पादुके त्वं सुवर्णम् कुहकजनविदूरे सत्पते लब्धवृत्ते कनुकलु विदितस्ते कोऽप्यसौधातुवादः